वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निक महाभाष्ये प्रत्याहाराह्निके ऐवन् सूत्रे अकारस्य विवृतोपदेशः इति पाठ्यांशं प्रस्तौमि। अस्य पाठ्यांशस्य मुख्यानि उद्देश्यानि भवन्ति इदं प्रत्याहाराह्निकम् इत्युच्यते। प्रत्याहार प्रयोजकानि माहेश्वर सूत्राणि अत्र विव्रियन्ते। तेषु संधिः कुतो न भवति इति एकः प्रस्तावः। द्वितीयः सवर्णग्रहणार्थम् अकारस्य विवृतोपदेशः कर्तव्यः इति। तृतीयः अंशः वार्तिकं वर्तते। अकारस्य विवृतोपदेशः आकारग्रहणार्थः इति। तत्र विवृतोपदेशः इत्येव वर्तते। कृतः इत्यपि अध्याहर्तुं शक्यते, कर्तव्यः इत्यपि अध्याहर्तुं शक्यते। पक्षद्वये कः पक्षः स्वीकार्यः इति विचारः प्रस्तूयते। कृतः इति एकः पक्षः, कर्तव्यः इति अपरः पक्षः। अन्यः अंशः भाष्यकाराणां सिद्धान्तः। वयं तु ब्रूमः इत्यादिना भाष्यकारैः सिद्धान्तः प्रतिपादितः। एते अंशाः प्रधानतया अत्र पाठ्यांशे प्रस्तूयन्ते। उपोद्घातः। अस्य आह्निकस्य प्रत्याहाराह्निकम् इति नाम। इदं द्वितीयम् आह्निकम्। प्रथमम् आह्निकं किं? पस्पशाह्निकम्। पस्पशाह्निकम् उपोद्घातरूपम्। अध शब्दानुशासनम् इति ग्रन्थेन पस्पशाह्निकम् आरब्धम्। तस्मिन् आह्निके अध वर्णोपदेशः किमर्थः इति आक्षेपं कृत्वा वर्णोपदेशस्य प्रयोजनानि उक्तानि। अनुबन्धकरणार्थश्च इत्यादिना प्रयोजनानि उक्तानि तस्मिन् आह्निके। अस्मिन् आह्निके माहेश्वर सूत्राणि यानि वर्तन्ते तेषां वर्णानां विशेषरूपेण तत्तद्वर्णानां विशेष विचारः क्रियते। तदनन्तर प्रस्तावः माहेश्वर सूत्रेषु संधिः कुतो न भवति। सुध्युपास्यः, हरये, नायकः इत्यादीनि सन्ति बहूनि उदाहरणानि। तत्र संधिकार्याणि क्रियन्ते। एवमेव अत्रापि संधिकार्यं कुतो न प्रवर्तते इति कश्चन आक्षेपः। तस्य समाधानं पाठ्यांशे उच्यते। तदनन्तरम् अस्य आह्निकस्य आरम्भः कृतः अकारस्य विवृतोपदेशः आकारग्रहणार्थः इति। अकारस्य विवृतोपदेशः आकारग्रहणार्थः इति। अस्मिन् वार्तिके विवृतोपदेशः इत्युक्तं। नाम अकारस्य विवृतोपदेशः आवश्यकः। कुतः आवश्यकः? सवर्णग्रहणार्थम्।
अकारेण आकारस्यापि यथा ग्रहणं स्यात् तदर्थं विवृतोपदेशः कर्तव्यः इत्यभिप्रायेण वार्तिककृत इदं वार्तिकम् आरब्धम्। अस्य वार्तिकस्य व्याख्यानं पाठ्यांशे क्रियते। अस्य वार्तिकस्य व्याख्यान संदर्भे द्विधा व्याख्यानम् उपलभ्यते। द्वयोरपि व्याख्यानयोः प्रस्तावः क्रियते। द्वयोः किं व्याख्यानं भाष्यारूढं भवति इति विचारः अपि पाठ्यांशे क्रियते। तदनन्तरम् अत्र सिद्धान्तः कः वयं तु ब्रूमः इत्यादिना ग्रन्थसन्दर्भेण भाष्यकारैः यः अभिप्रेतः सिद्धान्तः सः अत्र प्रस्तूयते। इदम् आह्निकं प्रत्याहाराह्निकं। कुतः अस्य आह्निकस्य प्रत्याहाराह्निकम् इति नाम? प्रत्याहाराः अत्र विव्रियन्ते वा न? तर्हि कुतः प्रत्याहाराह्निकम् इति अस्य नाम? प्रत्याहार प्रयोजकानि यानि सूत्राणि ऐवन् ऋलक् इत्यादीनि वर्तन्ते तेषाम् अत्र विवरणं क्रियते। पुनः प्रश्नः भवति, पस्पशाह्निके एव वर्णोपदेश विषये अयं प्रस्तावः आगतः। कथम् आगतः? अथ वर्णोपदेशः किमर्थः इति किल? तत्र प्रस्तावः आगतः। पुनः अत्र प्रस्तावः कुतः क्रियते इत्युक्तौ अथ वर्णोपदेशः किमर्थः इति ग्रन्थेन वर्णोपदेशस्य सर्वस्यापि प्रयोजनं प्रस्तुतम्। ऐवन् ऋलक् इति यानि 14 सूत्राणि वर्तन्ते तेषां 14 सूत्राणां किं प्रयोजनम् इति। किं प्रयोजनम् उक्तं तत्र स्मर्यते वा? अनुबन्धकरणार्थश्च। अनुबन्धकरणं प्रयोजनम्। अनुबन्धकरणं कुत्र अनुबन्धाः क्रियन्ते? माहेश्वरसूत्रेषु आद्याः वर्णाः वर्तन्ते। ऐवुन् ऐवु ऋलक् ऋल् एवं रीत्या आद्याः वर्णाः वर्तन्ते। ते वर्णाः महेश्वरेण परमेश्वरेण यः नृत्यं कृतं ततः डमरुक निनादवशात् नादवशात् ते प्राप्ताः 14 सूत्रात्मकाः वर्णाः। केन प्राप्ताः? पाणिनिना। एवञ्च 14 सूत्रेषु आद्याः वर्णाः परमेश्वरस्य अनुग्रहेण प्राप्ताः। एतेषाम् उपदेशः किमर्थः? ऐवुन् णकारः नकारः ऋलक् ककारः एते वर्णाः कीदृशाः? अनुबन्धाः। अनुबन्धकरणार्थम् अनुबन्धात्मकवर्ण संयोजनार्थम् एते वर्णाः पाणिनये उपदिष्टाः। अर्थात् आद्याः वर्णाः साक्षात् पाणिनिना परमेश्वरस्य अनुग्रहेण प्राप्ताः। एते वर्णाः परमेश्वरेण उपदिष्टाः। अयम् अत्र भेदः वर्तते। तत्र संशयः भवति। माहेश्वर सूत्रेषु ऐवुन् इत्यादिषु संधिकार्यं कुतो न भवति इति। अर्थात्
इको यणचि एचो यवायावः मध्वरिः सुध्युपास्यः अकस्सवर्णे दीर्घः श्रीशः विष्णुदयः। एतैः सूत्रैः संधिकार्याणि विधीयन्ते। आ इ वु इकारः इक् प्रत्याहारान्तर्गतः, उकारः अच् परत्वेन वर्तते। तदानीं सुध्युपास्यः इतिवत् यणादेशः कुतो न भवति? हरये इतिवत् एवोङ् ऐ औच् इत्यादौ अयादिकं कुतो न प्रवर्तते इति संशयः भवति। इदम् अवश्यं ज्ञातव्यम्। यद्यपि पश्पशाह्निकस्य आरम्भे अस्य प्रस्तावः नास्ति, परन्तु व्याख्यातृभिः अयं प्रस्तावः कृतः। अतः अवश्यं ज्ञातव्यम्। कुतः संधिकार्यं न प्रवर्तते? संहितायाः अविवक्षया संधिकार्यं न प्रवर्तते इति। कथं संहितायाः अविवक्षा इति संशयः भवति। संहितायाः अविवक्षा इत्युक्तं किल? का नाम संहिता? परसन्निकर्षः संहिता। परसन्निकर्षः को वार्थः? वर्णानाम् अतिशयितः सन्निधिः संहिता संज्ञा भवति। नाम वर्णस्य उच्चारणार्थं कश्चन कालः अपेक्ष्यते। तदनन्तरं यावान् कालः स्वीक्रियते तर्हि तत्र वर्णानां विलम्बेन उच्चारणम् इत्युच्यते। तत्र संहिता नैव वर्तते। यत्र संहिता वर्तते तत्रैव संधिकार्याणि प्रवर्तन्ते। प्रकृते संहिता विवक्षाधीना भवति। व्याकरणशास्त्रे विवक्षायाः अत्यन्तं प्राधान्यं वर्तते। विवक्षातः कारकाणि भवन्ति। एवं रीत्या सर्वत्र विवक्षायाः प्राधान्यं वर्तते। अत्र ऐवुन् इत्यादौ संहिताकार्याणां प्रवृत्तिः कुतो न भवति इत्यस्य समाधानं संहितायाः अविवक्षा। कुतः? यत्र कुत्रापि संहिता विवक्ष्यते, संहिता न विवक्ष्यते इति अस्मदधीनं भवति वा इत्युक्तौ तथा न। संहितायाः कुत्र विवक्षा कार्या, कुत्र विवक्षा न कार्या इत्यत्र किञ्चित् प्रमाणं वर्तते। किं प्रमाणं? संहितैकपदे नित्या, नित्या धातूपसर्गयोः, नित्या समासे च वाक्ये तु सा विवक्षामपेक्षते। कुत्रचित् संहिता नित्या, कुत्रचित् संहिता विवक्षाधीना भवति। कुत्र नित्या भवति? संहिता एकपदे नित्या। एकपदं नाम गार्ग्यायनः। गार्ग्य आयन प्रकृति प्रत्यय समुदायः। गार्ग्यायनः एकपदम्। अत्र गार्ग्यायनः इत्यत्र संहितायाः नित्यत्वेन संधिकार्यम् अवश्यं कार्यम्। संहिता एकपदे नित्या। नित्या धातूपसर्गयोः, धातोः उपसर्गस्य च संहिता नित्या भवति। नित्या समासे शिवालयः, शिवस्य आलयः, शिव आलय, आलयः। तत्र शिवालयः इत्येव वक्तव्यं। शिव आलयः इति वक्तुं न शक्यते। कुतः? संधिकार्यं तत्र अवश्यं कार्यं संहितायाः नित्यत्वात्। परन्तु वाक्ये तु सा विवक्षामपेक्षते। वाक्ये तावत्
सा संहिता विवक्षाधीना भवति। अतः ऐवुन् इत्यादीनां वाक्यत्वेन अत्र संहितायाः विवक्षाधीनत्वेन संहिता नैव विवक्ष्यते। यदि संहिता न विवक्ष्यते तर्हि सन्धिकार्यम् अत्र न प्रवर्तते इति समाधानम्। इदम् आह्निकम् अनेन वार्तिकेन आरभ्यते। केन वार्तिकेन? अकारस्य विवृतोपदेशः आकारग्रहणार्थः इति। अकारस्य विवृतोपदेशः। किमर्थम् अकारस्य विवृतोपदेशः इत्युक्तौ अकारेण आकारस्यापि ग्रहणं स्यात् इति धिया। नाम अकारेण आकारोपि यथा गृह्णीयात् तदर्थम्। कुतः न गृह्णाति? यदि स्थानभेदः वर्तते अथवा यदि प्रयत्नभेदः वर्तते तदानीम् अकारः आकारं न गृह्णाति। कुतः? कुतः न गृह्णाति? तुल्यास्य प्रयत्नं सवर्णं, सवर्णसंज्ञा उच्यते। ययोः सवर्णसंज्ञा वर्तते तत्रैव ग्राहकसूत्रं प्रवर्तते। किं तत् ग्राहकसूत्रम् इत्युक्तौ अनुदित् सवर्णस्य च प्रत्ययः इति। अनुदित् सवर्णस्य च प्रत्ययः को वार्थः? अविधीयमानः अन् स्वसवर्णानां ग्राहकः भवति। यदि आकारः सर्वदा विवृतप्रयत्नकः, अकारः संवृतप्रयत्नकः यदि स्यात् तर्हि तुल्यास्य प्रयत्नं सवर्णम्। तुल्यास्य प्रयत्नम् आस्यञ्च प्रयत्नश्च आस्य प्रयत्नौ। तुल्यौ आस्य प्रयत्नौ यस्य तत्, यस्य समुदायस्य तत् तुल्यास्य प्रयत्नम्। अर्थात् किम् अपेक्षते? स्थानसाम्यम् अपेक्षते। एवमेव अन्यत् किम् अपेक्षते? प्रयत्नसाम्यमपि तत्र अपेक्ष्यते। तुल्यास्य प्रयत्नं सवर्णम् इत्युक्तम्। तुल्यास्य, आस्य नाम मुखं वा? न। आस्ये भवम् आस्यम्। अत्र आस्य शब्देन मुखं नार्थः, मुखान्तर्गत स्थानानि। नाम स्थानानि कानि? शिक्षायां, पाणिनीय शिक्षायाम् उक्तानि। तान्येव स्थानानि बालबोधाय सिद्धान्तकौमुद्याम् अन्यत्रापि प्रोक्तानि। अकुह विसर्जनीयानां कंठः, इचु यशानां तालु, ऋटुरसानां मूर्ध, लुतुलसानां दन्ताः, उपो पद्मानीयानाम् ओष्ठौ। एवं रीत्या कस्य वर्णस्य किं स्थानं भवति इति स्थान विवेकः कृतः। एवं अकारस्य कः यत्नः, आकारस्य कः प्रयत्नः इत्यपि ज्ञातव्यम्। तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र कः तत्र स्वीक्रियते? यत्नपदेन प्रयत्नपदेन आभ्यन्तर प्रयत्नः। नाम अकारस्य आकारस्य च प्रयत्नसाम्यमपि अपेक्ष्यते। प्रयत्नसाम्यमपि अपेक्ष्यते। तत्र कुतः स्थानसाम्यं प्रयत्नसाम्यम् आवश्यकम्? यतः ययोः
सवर्णसंज्ञा वर्तते तयोरेव सवर्णग्राहकत्वं तत्रैव अनुदित सवर्णस्य च प्रत्ययः इति सूत्रं तत्रैव प्रवर्तते। अतः अकारस्य आकारस्य च प्रयत्नसाम्य संपादनाय किमुक्तं तत्र अकारस्य विवृतोपदेशः इत्युक्तम्। अकारस्य विवृतोपदेशः कार्यः इति। अकारस्य विवृतोपदेशः यदि अकारः संवृतः स्यात् तर्हि आकारः विवृतः भवेत्। अतः तत्र सवर्णग्राहकसूत्रं न प्रवर्तेत। के आभ्यन्तरप्रयत्नाः स्पृष्ट ईषद्विवृत विवृत संवृतभेदेन पंचविधाः आभ्यंतर प्रयत्नाः। अतः अकारेण आकारस्य ग्रहणार्थम् अकारस्य विवृतोपदेशः कर्तव्यः इति वार्तिककृत उक्तं कर्तव्यः इति नास्ति वार्तिके। किमस्ति? अकारस्य विवृतोपदेशः आकार ग्रहणार्थः इति। किं वार्तिकम्? अकारस्य विवृतोपदेशः। अस्य वार्तिकस्य व्याख्यानं क्रियते। विवृतोपदेशः विवृतस्य उपदेशः विवृतोपदेशः नाम विवृतः अत्र उपदिश्यते वा? विवृतः नाम धर्मी भवति। विवृतः ऐवुन् इत्यत्र अकारः अस्त्येव। अपूर्वतया अस्य उपदेशस्य आवश्यकता नास्ति। ऐवन् सूत्रे अकारः अस्ति। अतः विवृतोपदेशः इति कथं विवृतस्य उपदेशः इति? न, अकारः स्वतः वर्तते। विवृतस्य अकारस्य उपदेशस्य आवश्यकता नास्ति। कुतः? स्वतः अकारस्य वर्णसमाम्नाये सत्वात्। अतः विवृतपदं विवृतत्वधर्मपरं नाम अकारः विवृतत्वेन उपदेष्टव्यः इत्यर्थः। अयम् अकारः विवृतः इति ज्ञातव्यः इति। किं प्रयोजनम्? अकारस्य अकारः विवृतोपदेशः इत्यस्य किं प्रयोजनम्? आकारग्रहणम्। अकारेण आकारस्यापि ग्रहणं यथा स्यात् तदर्थम् अत्र अकारस्य विवृतत्वम् अकारः विवृतः इति प्रतिज्ञेयः इति। भाष्यकारैः तस्य वार्तिकस्य व्याख्यानसन्दर्भे उक्तम् अकारस्य विवृतोपदेशः आकारग्रहणार्थः। कुतः? सवर्णग्रहणेन ग्रहणं न स्यात् इति भाष्यवचनम्। सवर्णग्रहणेन ग्रहणं न स्यात्। सवर्णग्रहणेन इत्यस्य को अर्थः? ग्रहणं न स्यात् भवतु। सवर्णग्रहणेन इत्यस्य ग्रहणशब्दः करणप्रत्ययान्तः इति ज्ञातव्यम्। गृह्णन्ति अनेन इति ग्रहणम्। करणार्थे ल्युट् प्रत्ययः। गृह्णन्ति अनेन ग्रहणम्। सवर्णानां ग्रहणं सवर्णग्रहणम्। सवर्णानां ग्रहणं सवर्णानाम् इति कर्मणि षष्ठी। ग्रहणम् इत्युक्तौ ग्राहकं सूत्रम्। इदं सूत्रं
कान् वर्णान् गृह्णाति? सवर्णान् वर्णान् गृह्णाति। एवञ्च सवर्णग्रहणेन ग्रहणं यथा स्यात् इति। सवर्णग्राहकं सूत्रं किम्? अनुदित् सवर्णस्य च प्रत्ययः। अप्रत्यय इत्यस्यैव फलितार्थः भाष्ये भाष्यकारैरुक्तं भाव्यमानेन सवर्णानां ग्रहणं न। भाव्यमानेन सवर्णानां ग्रहणं न। ये भाव्यन्ते, भाव्यन्ते नाम ये विधीयन्ते ते सवर्णग्राहकाः न भवन्ति। अतएव अस्य सूत्रस्य कथम् अर्थः लभ्यते? अविधीयमानः अन् स्वसवर्णस्य ग्राहकः न भवति इति। तर्हि मास्तु अकारेण आकारस्य ग्रहणं मास्तु। तर्हि को दोषः? किमर्थम् इदं वार्तिकं वार्तिककृत प्रवर्तितम् इत्युक्तौ यदि अकारेण आकारस्य ग्रहणं न स्यात् तर्हि पश्यन्तु अकः सवर्णे दीर्घः। शिव अर्चनं, शिवस्य अर्चनं शिवार्चनं, शिव अर्चनं। अकः सवर्णे अचि परे सवर्णदीर्घः विधीयते, दीर्घः विधीयते। सवर्णाच् इदानीं शिव इत्यत्र अकारः वर्तते, अर्चनम् इत्यत्र अकारः वर्तते, तत्र चिन्ता नास्ति, सवर्णदीर्घः प्रवर्तते। परन्तु यत्र शिवालयः, शिव आलयः, यदि शिव इत्यत्र अकारः संवृतः स्यात्, आकारः विवृतः, अतः अकः सवर्णाच् परत्वम् अस्ति वा? नास्ति। तर्हि सवर्णदीर्घः तत्र न भवेत्। एतादृशाः दोषाः प्रसज्यन्ते। तादृशदोषवारणाय परिहाराय अकारेण आकारस्यापि ग्रहणसम्पादनाय किमुक्तं वार्तिककृत? अकारस्य विवृतोपदेशः इति वार्तिककृत उक्तम् इति ज्ञेयम्। अकारेण आकारः कुतः न गृह्यते इति भाष्यकारैः प्रश्नः कृतः। प्रश्नं कृत्वा तैरेव समाहितं। किं समाहितं? विवारभेदात् इति। विवारभेदात् यदि अकारः संवृतः आकारः विवृतः तर्हि प्रयत्नभेदः वर्तते। प्रयत्नभेदेन अकारेण आकारस्य ग्रहणं न स्यात् इति। परन्तु विवारभेदात् इत्युक्तम् आभ्यन्तरप्रयत्नेषु विवारः अस्ति वा? नास्ति। किमस्ति? स्पृष्ट, एष स्पृष्ट, ईषद्विवृत, विवृत, संवृत, पञ्च आभ्यन्तरप्रयत्नाः। पञ्चसु विवारः नास्ति इत्युक्तौ विवारपदेन अत्र विवृतः विवक्ष्यते। विवारस्य को वार्थः? विवारयतीति विवारः। विवारयति वि उपसर्गपूर्वात् व्री धातोः ण्यन्तात् निजन्तात् अच् प्रत्ययः। केन सूत्रेण अच् प्रत्ययः? नन्दिग्रहि पचादिभ्यः ल्यु निन्यचः निन्यचः इति। पचादिगणे पठितः, अतः पचादित्वात् अच् प्रत्यये विवारयतीति
विवारः। विवारयति नाम विकासयति इति विवारः। विवारभेदात् अकारेण आकारस्य ग्रहणं न स्यात्, अतः विवृतोपदेशः आवश्यकः इत्युक्तं भाष्यकारैः। अत्र केनचित् शंका कृता, विवारभेदात् आकारेण आकारस्य ग्रहणं न भवति इत्युच्यते। केवलं विवारभेदः इत्येव कुतः उच्यते? कालभेदोऽपि अस्ति। कथं कालभेदः? अकारः आकारः। अकारः कः? ह्रस्वः। आकारः दीर्घः। ह्रस्व दीर्घ प्लुतभेदेन अच् त्रिविधः किल? केन उक्तम्? ऊकालो झस्व दीर्घ प्लुतः। ऊकालः अच् ह्रस्व दीर्घ प्लुतः। ऊकालः अस्य अर्थं भवन्तः सर्वे जानन्ति। वां काल इव कालः यस्य सः अच् क्रमात् ह्रस्वः दीर्घः प्लुतः एतत् संज्ञकः भवति। अर्थात् एकमात्रिकः ह्रस्वः, द्विमात्रिकः दीर्घः, त्रिमात्रिकः प्लुतः। इदानीं आ एकमात्रिकः, आ द्विमात्रिकः। अनयोः यथा आभ्यन्तर प्रयत्न भेदः वर्तते तथा अन्यः कालभेदोऽपि वर्तते। अतः कालभेदस्य सत्वेन यथा विवारभेदः इत्युच्यते तथा कालभेदः इति कुतः नोच्यते इति प्रश्नः भवतु। कालभेदः अपि ग्राह्यः इति किल भवता उक्तम्? किमर्थम् इयं शंका क्रियते? ग्राहकसूत्रं कुत्र प्रवर्तते? यत्र सवर्णसंज्ञा वर्तते। सवर्णसंज्ञा सूत्रं किम्? तुल्यास्य प्रयत्नं सवर्णम्। तुल्यास्य प्रयत्नम् इति किल? नाम ताल्वादि स्थान साम्यम् अपेक्ष्यते। स्थानानि जानन्ति भवन्तः सर्वे। कस्य वर्णस्य किं स्थानम् इत्यपि जानन्ति। अकुह विसर्जनीयानां कण्ठः, इचु यशानां तालु इत्यादि रीत्या कस्य वर्णस्य किं स्थानमिति ज्ञातप्रायमेव। एवञ्च स्थानसाम्यम् एकम्। सवर्णसंज्ञा प्रयोजकं स्थानसाम्यम्। एवम् अन्यत् साम्यं वर्तते प्रयत्नसाम्यम्। यत्नः द्विधा वर्तते। आभ्यन्तरप्रयत्नः, बाह्यप्रयत्नः। अत्र प्रयत्नपदेन कः यत्नः ग्राह्यः? प्रयत्नः। प्रकृष्टः यत्नः प्रयत्नः। अतः प्रयत्नपदेन आभ्यन्तरप्रयत्नः ग्राह्यः। स च पञ्चविधः। इदानीं कालः कुत्र अन्तर्भूतः वक्तव्यम्? स्थानेषु अन्तर्भूतं वा, प्रयत्नेषु अन्तर्भूतं वा, कुत्र अन्तर्भूतम् इति एकवारं परिशीलनीयम्। प्रयत्नः द्विधा वर्तते इत्युक्तं। बाह्यप्रयत्नः, आभ्यन्तरप्रयत्नः इति। भवता किमुच्यते? प्रयत्नपदेन आभ्यन्तरप्रयत्नः ग्राह्यः इति। परन्तु बाह्य यत्नोऽपि वर्तते किल?
బాహ్య ప్రయత్నః కుతః న గ్రాహ్యః ఇత్యుక్తౌ బాహ్య ప్రయత్నః నామ యత్నః బాహ్య ప్రయత్నః సవర్ణ సంజ్ఞాయాం ప్రయోజకః న భవతి కుత్ర తస్య బాహ్య ప్రయత్నస్య ప్రయోజకత్వం ఆంతరతమ్య పరీక్షాయాం బాహ్య ప్రయత్నస్య ఉపయోగः వర్తతే ఇదానీం కాలः ఆస్య బహిర్భూతः భవతి ఆస్య బహిర్భూతः నామ స్థానేషు అంతర్గతः న భవతి అయం కాలः एवं पंचविधः कैश्चित् चतुर्विधः आभ्यंतर प्रयत्नः इत्युच्यते एवं सप्तविधः इत्यपि उच्यते भवतु नाम आभ्यंतर प्रयत्नेषु कालः अपि नान्तर्गतः एवञ्च कालः आस्य बहिर्भूतः एवमेव आभ्यंतर प्रयत्न बहिर्भूतः भवति भाष्यकारैः अत्र संदर्भे उक्तं तेन स्यादेव कालभिन्नस्य ग्रहणं न पुनः विवारभिन्नस्य तेन स्यादेव कालभिन्नस्य ग्रहणं कालभिन्नस्य ग्रहणं स्यादेव कुतः अयं कालः सवर्ण संज्ञा प्रयोजकानि स्थानानि वर्तन्ते तत्र अंतर्भूतः न भवति सवर्ण संज्ञा प्रयोजकाः प्रयत्नाः वर्तन्ते तत्रापि अंतर्भूतः न भवति अतः कालभिन्नस्य ग्रहणं भवत्येव न पुनः विवारभिन्नस्य तावत् ग्रहणं भवति भवतु आ एकमात्रिकः आ द्विमात्रिकः कालभेदः वर्तते कालभेदस्य सत्वेपि अस्माकं क्षतिः नास्ति कुतः कालः आस्य प्रयत्न बाह्यः भवति अतः अकारेण कालभेदस्य सत्वेपि आकारस्य ग्रहणं भवत्येव तुल्यास्य प्रयत्नं सवर्णम् इत्युक्तं किल तुल्यास्य आस्य आस्यं पूर्वम् उक्तं तदेव पुनरेकवारं विव्रियते दार्ढ्याय आस्ये भवम् आस्यम् आस्ये भवं तद्धितान्तम् इदं रूपम् स्थानम् आस्य पदेन उच्यते स्थानानि कानि पूर्वमेव पाठितानि कंठः मूर्धा तालु ओष्ठौ इत्यादीनि स्थानानि प्रसिद्धतया वर्तन्ते कस्य स्थानस्य कस्य वर्णस्य किं स्थानम् एतदपि ज्ञातम् यत्नस्य द्वैविध्यं तदपि ज्ञातम् तदनन्तरं सवर्ण संज्ञा प्रयोजकः यः आभ्यंतर प्रयत्नः वर्तते तदपि ज्ञातम् बाह्य प्रयत्नाः सन्ति बाह्य प्रयत्नाः सवर्ण संज्ञा प्रयोजकाः न भवन्ति इत्युक्तं तेपि संग्रहेण ज्ञातव्याः बाह्य प्रयत्नाः कति 11 ते के विवारः संवारः श्वासः नादः घोषः अघोषः अल्पप्राणः महाप्राणः उदात्तः अनुदात्तः स्वरितः एते बाह्य प्रयत्नाः एते बाह्य प्रयत्नाः कुत्र उपयुज्यन्ते
आन्तरतम्य परीक्षायां यदि द्वयोः वर्णयोः स्थानसाम्यमस्ति प्रयत्नसाम्यमस्ति नाम एकस्य वर्णस्य स्थाने कश्चन आदेशः कर्तव्यः अस्य वर्णस्य स्थानसाम्यं प्रयत्नसाम्यं बहूनां वर्तते तर्हि बहुषु किं कार्यम् इति संशयः भवति तदर्थं पाणिनिना उक्तं स्थानेन्तरतमः प्रसंगे सति सदृशतमः आदेशः भवति सदृशतमः स्थानसाम्यं वर्तते प्रयत्नसाम्यं वर्तते तर्हि तदानीम् आन्तरतम्यपरीक्षायाम् एते बाह्यप्रयत्नाः उपयुज्यन्ते कस्य 11 बाह्यप्रयत्नाः संग्रहेण उच्यते कस्य वर्णस्य कः बाह्यप्रयत्नः पश्यन्तु तत्र खर् ख फ छ ठ खर् तस्य विवारः श्वासः अघोषः हश् संवारः नादः घोषः नाम ख फ छ ठ च ट त अपशेषस एते खर्पदेन उच्यन्ते एतेषां विवारः श्वासः अघोषः हश् इति प्रत्याहारः हश् प्रत्याहारान्तर्गताः ये वर्णाः वर्तन्ते तेषां संवारः नादः घोषः एवं कचडतप गजडदप यमगणन यवरल एतेषां बाह्यप्रयत्नः अल्पप्राणः एवं ख फ छ ट थ झ भ घ ढ ध शेष सः एते महाप्राण प्रयत्नवन्तः इति स्थान प्रयत्न विवेकः अवश्यं तत्र अस्माभिः ज्ञातव्यः अत्र विशेष विचारः क्रियते अकारः अकारस्य विवृतोपदेशः इति विवृतोपदेशः इत्यत्र द्विधा व्याख्यानं कर्तुं शक्यते विवृतोपदेशः कृतो वा कर्तव्यो वा इति प्रश्नः कृतः कर्तव्यो वा अपूर्वतया कर्तव्यो वा अथवा कृतस्य प्रयोजनम् अन्वाख्यायते वा इति प्रश्नः अनुबन्धकरणार्थः वर्णोपदेशः इत्युक्तम् एतानि सर्वाणि माहेश्वरसूत्राणि कर्तव्यः इति अध्याहारः अत्र युज्यते वा उचितं भवति वा इति अस्माभिः परिशीलनीयम् एवञ्च इदानीं पक्षद्वयम् आगतम् अकारस्य विवृतोपदेशः कर्तव्यः नाम संवृतत्वेन उपदिश्यमानस्य विवृतोपदेशः चोद्यते इति एकः विवृतोपदेशः कृतः कृतस्य प्रयोजनम् अन्वाख्यायते इति एतयोः कः पक्षः युक्ततरः इति विविच्यते पक्षद्वये कृतः इति पदस्य अध्याहार एव उचितः कृतस्य विवृतोपदेशस्य प्रयोजनम् अन्वाख्यायते इति अत्र प्रमाणं किं भवति इति चिन्तनीयम् कर्तव्यः इत्येव कुतः अध्याहर्तव्यम् कुतः इत्येव कुतः कृतः इत्येव कुतः अध्याहर्तव्यम् अनयोः
विनिगमना कुत्र वर्तते इति प्रश्नः आगच्छति। अतः अस्य प्रश्नस्य समाधानं प्रस्तूयते भाष्ये। किमत्र प्रस्तूयते? अ अ इति सूत्रम्। इदम् अष्टाध्याय्याम् अन्तिमं सूत्रं भवति। अनेन सूत्रेण किम् उच्यते इत्युक्तौ विवृतमनूद्य संवृतः अनेन विधीयते इति। विवृतमनूद्य संवृतः अनेन विधीयते इति। भवतु कथम् अस्य सूत्रस्य ज्ञापकत्वं? व्यर्थं सत् ज्ञापकं भवति इत्युक्तौ तत् विव्रियते। अष्टाध्याय्याम् अ अ इति सूत्रं वर्तते। अ इति ह्रस्वः, अ अयमपि एकमात्रिकः। अनेन सूत्रेण किं विधीयते? विवृतम् अनूद्य संवृतः विधीयते। विवृतस्य अकारस्य संवृतत्वं विधीयते। कुतः अस्य ज्ञापकत्वम् इत्युक्तौ विवृतत्वेन अयम् अकारः उपदिष्टः, विवृतत्वेन उपदेशेन सः संवृतरूपात् प्रच्युतः। वस्तुतः संवृतः विवृतत्वोपदेशेन संवृतत्वगुणात् प्रच्युतः। प्रच्युतस्य तस्य अ अ इति सूत्रेण पुनः संवृत एव प्रयोक्तव्यः इति व्यवस्थाप्यते। अतः किमुच्यते? विवृतमनूद्य संवृतः अनेन विधीयते इति। यदि अस्य सूत्रस्य अयमेव अर्थः वर्णसमाम्नाये अकारः संवृत एव स्यात् तर्हि संवृतत्वविधानं व्यर्थं स्यात्। व्यर्थं सत् किं ज्ञापयति? अकारस्य वर्णोपदेशे अकारः विवृतोपदेशः नाम विवृतत्वेन उपदिष्टः इति ज्ञापयति। एतावता अकारस्य विवृतत्वोपदेशे किं प्रमाणमित्युक्तम्? अ अ इति प्रमाणमित्युक्तम्। नाम व्यर्थं सत् सूत्रस्य ज्ञापकत्वं वक्तव्यं। परन्तु इदं सूत्रं व्यर्थं न भवति। कुतः अस्य सूत्रस्य वैयर्थ्यं नास्ति इत्युक्तौ अतिखट्वः अतिमालः खट्वाम् अतिक्रान्तः अतिखट्वः मालाम् अतिक्रान्तः अतिमालः। अनेन सूत्रेण किं विधीयते? तत्पुरुषसमासे अतिखट्वा अतिमाला इति स्थिते गोस्त्रियोरुपसर्जनस्य अनेन सूत्रेण ह्रस्वः विधीयते। इदानीं यदि आकारः तत्र आकारः कीदृशप्रयत्नकः? विवृतप्रयत्नकः। अतः आकारस्य स्थाने ह्रस्वः कः भवेत् इत्युक्तौ विवृतस्य आकारस्य स्थाने विवृतः प्राप्नोति। तद्वारणाय अ अ इति प्रत्यापत्तिवचनं सार्थकमेव, तस्य वैयर्थ्यमेव नास्ति। अस्य सूत्रस्य वैयर्थ्यस्य अभावेन
कथम अस्य सूत्रस्य ज्ञापकत्वम् इति आक्षेपः कृतः। तस्य समाधानं वक्तव्यं। भवता किमुक्तम्? अ अ इति सूत्रं सार्थकं भवति विवृत अकार वारणाय अतिखट्वः इत्यादौ इति किल भवता उक्तं, परन्तु तत्तु न युक्तं। कुतः? भाष्यकाराः वदन्ति नैव लोके न च वेदे विवृतः अकारः अस्ति। ख पुष्पमानय कथम् आनेतुं शक्यते? ख पुष्पम् अप्रसिद्धं भवति। शशशृङ्गमानय शशशृङ्गम् अप्रसिद्धं भवति। अतः शृङ्गस्य आनयनं न संगच्छते। यदस्ति स एव भवति। अत्र संवृतः वर्तते, संवृतः प्राप्नोति। अतः किम् अत्र उच्यते? सूत्रस्य संवृत एव भविष्यति इति। पुनः संवृतता प्रत्यापत्तेः आवश्यकता नास्ति। विवृतमनूज्य संवृतः विधीयते इत्युच्यते किल, तद्व्यर्थं स्यात्। व्यर्थं सत् ज्ञापनाय कल्पते इति। इदानीं विवृतोपदेशः अ अ इति सूत्रं ज्ञापकम् इत्युक्तम्। इदानीं प्रश्नः क्रियते, कृतः कर्तव्यो वा? भवता किमुच्यते? कर्तव्यः इति। मया उच्यते कृतः इति। कृतस्य प्रयोजनम् अन्वाख्यायते इति। भवता किमुच्यते? संवृतस्य उपदिश्यमानस्य विवृतोपदेशः चोद्यते इति। अनयोः मध्ये कः विशेषः वर्तते इति प्रश्नः भवति। सोऽपि कर्तुं अध्याहर्तुं शक्यते, एतदपि अध्याहर्तुं शक्यते। कृतः कर्तव्यः इति। कश्चात्र किमत्र वैलक्षण्यम् इति। तत्र विवृतोपदेशः इत्येव वर्तते। भवतु कृतस्य कर्तव्यस्य वा अध्याहारः। कृतः इति पदाध्याहारे, कर्तव्य इति पदस्य अध्याहारे वा लाघवं गौरवं वा किमपि नास्ति। लाघव गौरव चर्चायाः अभावेन किम् अत्र अध्याहर्तव्यं? कृतस्य इत्येव अध्याहर्तव्यम्। किमत्र विनिगमकं भवति इति चिन्तनीयम्। इत्युक्तौ माहेश्वरसूत्राणि भवन्ति, परमेश्वर अनुग्रहात् प्राप्तानि। अतः कर्तव्यम् इति पदस्य अध्याहारे औचित्यं किमपि नास्ति। इदानीं पक्षद्वयमागतम्। अकारस्य विवृतोपदेशः, कृतः कर्तव्यो वा, कृतस्य प्रयोजनम् अथवा अपूर्वतया कर्तव्यम् इति। संवृतस्य उपदिश्यमानस्य विवृतोपदेशः इति किल भवता उच्यते। तत्र भाष्यकाराः वदन्ति आहो पुरुषिका मात्रम्। एतत् आहो पुरुषिका मात्रम्। अहङ्कारेण भवान् एतत् सर्वं वदति। आहो पुरुषिका मात्रम्। कथम् एतस्य शब्दस्य व्युत्पत्तिः? अहो अहं पुरुष इति यः मन्यते सः अहो पुरुषः। अहो पुरुषः इति अहो पुरुषः मयूरयंसकादित्वात् समासः। अहङ्कारवान् इत्यर्थः। अहो पुरुषस्य भावः मनोज्ञादित्वात् उञि प्रत्यये
आहो पुरुषिका इति। आहो पुरुषिकैव आहो पुरुषिका मात्रं पुनः मयूरयंसकादित्वात् समासः। एवञ्च अहङ्कारेण एतत् सर्वं भवता उच्यते विवृतस्य उपदिश्यमानस्य प्रयोजनम् अन्वाख्यायते इति। एवञ्च भाष्यकाराणाम् आशयः भवति वयं तु ब्रूमः भवता यदुक्तम् अहङ्कारेण उक्तम् वयं तु ब्रूमः इति भाष्यकारैः अयं सिद्धान्तितः अयं विवृतप्रयत्नकः उपदिष्टः तस्य प्रयोजनम् अन्वाख्यायते इति। तत्र ज्ञापकं किम् अ इति। एवञ्च अकारस्य विवृतोपदेशः आकारग्रहणार्थः इति वार्तिककारस्य अभिप्रायः स्पष्टतया भाष्यकारैः प्रतिपादितः। एवञ्च विवृतस्य उपदिश्यमानस्य प्रयोजनम् अन्वाख्यायते इति सिद्धान्तसिद्धं ज्ञातं समाप्तम्।